नाम्नां साष्टसहस्रं च ब्रूहि गार्ग्यमहामते। महालक्ष्म्या महादेव्या भुक्तिमुक्त्यर्थसिद्धये। श्रीगार्ग्य उवाच सनत्कुमारमासीनं द्वादशादित्यसन्निभम् अपृच्छन् योगिनो भक्त्या योगिनामर्थसिद्धये। सर्वलौकिककर्मभ्यो विमुक्तानां हिताय वै भुक्तिमुक्तिं प्रदं जप्यामनुब्रूहि दयानिधे। सनत्कुमार भगवन् सर्वज्ञोऽसि विशेषतः आस्तिक्यसिद्धये नॄणां क्षिप्रधर्मार्थसाधनम्। हित्यन्ति मानवाः सर्वे धनाभावेन केवलं सिद्ध्यन्ति धनिनोऽन्यस्य नैव धर्मार्थकामनाः। दारिद्र्यध्वंसिनी नाम केन विद्या प्रकीर्तिता केन वा ब्रह्मविद्यापि केन मृत्युविनाशिनी। सर्वासां सार्वभूतैका विद्यानां केन कीर्तिता प्रत्यक्षं सिद्धिदा ब्रह्मन्तामाचक्ष्वदयानिधे। श्रीसनत्कुमार उवाच साधुपृष्टं महाभागाः सर्वलोकहितैषिणः महतामेष धर्मश्च नान्येषामिति मे मतिः। ब्रह्मविष्णुमहादेवा महेन्द्रादिमहात्मभिः सम्प्रोक्तं कथयाम्यद्य लक्ष्मीनामसहस्रकम्। यस्योच्चारणमात्रेण दारिद्र्यान्मुच्यते नरः किं पुनस्तज्जपाच्चापि सर्वेष्टार्थानवाप्नुयात्। अस्य श्रीलक्ष्मीदिव्यसहस्रनामस्तोत्रमहामन्त्रस्य आनन्दकर्तमचिक्लीतेन्दिरासुतादयो महात्मानो महर्षयः अनुष्टुप्छन्दः। विष्णुमायाशक्तिः महालक्ष्मी परादेवता। श्रीमहालक्ष्मीप्रसादद्वारा सर्वेष्टार्थसिद्ध्यर्थे जपे विनियोगः श्रीमित्यादिषडङ्गन्यासः। శ్రీ లక్ష్మీ సహస్రనామ స్తోత్రం 10 శ్లోకాలు పూర్తిగా.